Please like and subscribe to Nisha's Classics and press the bell icon. ॐ गङ्गणपतये नमः। अथ एकाक्षरगणपतिकवचम्। श्रीगणेशाय नमः। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने, कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः, इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा, वदेद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि, नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम्, यस्य स्मरणमात्रेण न विघ्ना प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः, तेषां क्वापि भयं नास्ति। संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं, न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः, तथेदं कवचं देवी दुर्लभं भुवि मानवै। गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित्, तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः, त्रिष्टुप् विघ्नेशो देवता परिकीर्तिता। ज्ञानबीजं शक्तिरोङ्कार सर्वकामार्थसिद्धये, सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। अथ ध्यानम्। रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं, पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तम्। शक्त्या युक्तं गजास्यं प्रथुतरजठरं नागयज्ञोपवीतं, देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचम्। गणेशो मे शिरः पातु, भालं पातु गजाननः, नेत्रे गणपतिः पातु गजकर्णः श्रुती मम। कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः, मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो, दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु, कष्टं पातु महोत्कटः। स्कन्धो पातु गजस्कन्धो, बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो, वक्षः पातु महाबलः। हृदयं मे गणपतिरुदरं मे महोदरः, नाभि गम्भीरहृदयः पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु, गुह्यं मे गुहपूजितः। उरु मे पातु कौमारं, जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु, गुल्फो मे धूर्जटिप्रियः। चरणौ दूर्जयः पातु, साङ्गं गणनायकः। आमोदो मे घ्रतः पातु, प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो, वामे विघ्नधरार्चितः। प्राचां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः।
नैऋत्यां सर्वविघ्नेश पातु नित्यं गणेश्वरः प्रतीचां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीश ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं ग्रहन्तारान् पौत्रान् सखींस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षमारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघे कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवद्धारयेद्यो नरः शुचिः एकबाहो शिरःकण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाशं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च इति श्रीरुद्रयामले एकाक्षरगणपतिकवचम् अथवा त्रैलोक्यमोहनकवचं सम्पूर्णम्।